कर्ता त्वं च भारिमं देवी पवित्रं कुरु चासनम्। ओम सर्वोपचारार्थे एतानि गन्धाक्षत पुष्पाणि समर्पयामि। ओम आधार शक्तये नमः। ओम कमलासनाय नमः। ओम कमलासन्ये नमः। कमलं पृथिव्यै नमः। पृथ्वी की प्रार्थना करियून। ओम वर्षमोसि समानानां ददामि सूर्यः इमं प्रतिष्ठामि यो मा कस्साविदासति। प्रार्थना नमस्कारान् पुष्पान् समर्पयामि। पृथिवी देव्यै नमः। कमलासनाय नमः। कमलावासिन्यै नमः। जल ओम आपो मामपि रक्षन्तु। गायत्री मंत्र जप करें। भीतर में दीप धूप जे रहल छै हुनका ध्यान करब। ओम चंद्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणसमुखादग्निरजायत। ओम भूर्भुवः दीपस्य देवतायै नमः। आवाहयामि स्थापयामि पूजयामि। दीप के ध्यान को प्रणाम करूं। ओम मा भूदीप देव रूपस्त्वं कर्म साक्षीय विघ्नकृत यावत् कर्म करिष्यामि तावत् त्वं सन्निधौ भव। शुभं करोति कल्याणम् आरोग्यं सुख संप्रदां शत्रुबुद्धि विनाशाय पूजादीपं नमोस्तुते। ओम भूर्भुवस्व दीपस्य देवतायै नमः। फेर फूल अक्षत लगा धूप जे रहल छै धूप के ध्यान करियौन। ओम धूरसि धूर्व धूर्वन्तं धूर्वतं जोष्मान् धूर्वतितं धूर्वजं वयं धूर्वामः देवानामसि मनितमगुं शश्नितमं बभ्रितमं दुष्टतमं देवहूतमं सर्वोपचारार्थे एतानि गन्धाक्षत पुष्पाणि समर्पयामि। गन्धर्वदेवत्याय धूपपात्राय नमः। धूपाय नमः। नमस्कारान् समर्पयामि। सूर्यादि पृथ्वी देवता विष्णु पूजन करने के लिए हाथ केरा पात को छोड़कर शुरू कर दिया। बीच में दे दो एकटा और दियौ ऊपर जे छै एकटा और पात कनि प्रसाद एकटा दऽ दियौ प्रसाद लगा के दऽ दियौ। एकटा कटोरा में दूटा दोना कटोरा में प्रसाद लगा दियौ। चक्कू चक्कू हेतै। चक्कू इधर होगा। दीपा, दीपा, यहाँ साइड में देखो। बहुत 12,256 छै ने। कान दे दे इसमें। कैसे? कैमरा तऽ हमरे झकास छै बाप। पुष्पाणि। ओम मा भूर्भुवस्वः श्री सूर्यादि पंचदेवता भ्यो नमः। इदं बिल्वपत्रम्। ओम मा भूर्भुवस्वः श्री सूर्यादि पंचदेवता भ्यो नमः। एतानि दुर्वादलानि। ओम मा भूर्भुवस्वः श्री सूर्यादि पंचदेवता भ्यो नमः। एतानि गन्धपुष्प धूपदीप ताम्बूल यथाभाग नानाविध नैवेद्यानि। ओम भूर्भुवस्वः श्री सूर्यादि पंचदेवताभ्यो नमः। निर्जलकिदम् आचमनीयम्। ओम भूर्भुवस्वः श्री सूर्यादि पंचदेवताभ्यो नमः। एष पुष्पाञ्जलि। ओम भूर्भुवस्वः श्री सूर्यादि पंचदेवताभ्यो नमः। प्रार्थना करियो। ओम कृष्णेन रजसा वृत्तमानो निवेशयन्नमृतन्मर्त्यञ्च हिरण्येन सविता रथेन देवो जाति भुवनानि पश्यन्। प्रार्थना नमस्कारान् पुष्पान् समर्पयामि। श्री सूर्यादि पंचदेवताभ्यो नमः। ज्योतिर्लिय। ओम भूर्भुवस्वः भगवन् श्री विष्णु इहा गच्छ इह तिष्ठ। जलक एतानि आद्य अर्घाचमनि स्नानीय पुनराचमनीयानि। ओम भूर्भुवस्वः भगवते श्री विष्णवे नमः। एकवर्धः। ओम भूर्भुवस्वः भगवते श्री विष्णवे नमः। फूल में चानन लगाकर ओम फूल में पीला फूल लिया। इदमनुलेपनम्। ओम भूर्भुवस्वः भगवते श्री विष्णवे नमः। ज्योतिर्लक एति अखिलाः। ओम भूर्भुवस्वः भगवते श्री विष्णवे नमः। एतानि पुष्पाणि।